जय श्री कृष्ण। सर्वप्रथमं संस्कृत दिनस्य शुभकामनाः। अद्यतनं दिनं संस्कृत दिनमस्ति। संपूर्ण विश्वे संस्कृत भाषायाः कृते नवषष्टितमवर्षतः इदं दिनं संस्कृत दिनरूपेण मन्यते। श्रावणी पूर्णिमा, रक्षाबंधन दिवसः संस्कृत दिनरूपेण आचर्यते। अतः सर्वेषां कृते संस्कृत दिनस्य शुभकामनाः। जय श्री कृष्ण। विश्वगीता प्रतिष्ठानं द्वारा आयोजिते अस्मिन् गीता संस्कृत शिक्षा वर्गे भवतां सर्वेषां हार्दिकं स्वागतं, वंदनम्, अभिनंदनम्। विश्वगीता प्रतिष्ठानं सर्वत्र गीतायाः प्रचार प्रसाराय अद्य संस्कृत दिन रूपेण आचरणं कुर्वन् संस्कृत भाषायाः प्रचाराय प्रसाराय अपि कार्यं करोति। वयं पश्यामः यद् गीता संस्कृतेन एव अस्ति। तर्हि यदि गीतायाः सम्यक् रूपेण अवगमनं करणीयं तर्हि संस्कृतम् अवश्यमेव पठनीयम्। संस्कृतं पठित्वा वयम् अवश्यमेव गीताम् अवगन्तुं शक्नुमः। इत्यर्थं निश्चयेन गीतायाः अध्ययनं परमावश्यकम् अस्ति। तो वयम् अत्र अवश्यमेव संस्कृतं पठामः, गीतां च पठामः। संस्कृतेन सह गीतायाः अध्ययनम्। अद्य वेदपूजन दिनम् अस्ति। वेदानां पूजनं क्रियते, संस्कृतग्रन्थानां पूजनं क्रियते। तर्हि अस्माकं महत् सौभाग्यं यत् वयं श्रीमद्भगवद्गीतायाः 17तम अध्यायस्य इदानीं पदच्छेदं, तेषां पदार्थम्, अन्वयं, तेषां सर्वं पदानां विषये परिचयं कृत्वा अनन्तरं पदार्थम् इतोपि किञ्चित् व्याख्यामपि जानीमः। अतः संस्कृतभाषायाः प्रचार प्रसाराय अद्य वयम् अत्र पश्यामः 17 अध्यायः अस्ति। श्लोकं वयम् आरम्भतः पठामः, प्रथमश्लोकतः। अग्रे यत्र अस्माभिः आरम्भः करणीयः तत्र वयम् अग्रे दशमश्लोकतः आरम्भं करिष्यामः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ 17 अर्जुन उवाच ये शास्त्रविधिमुत्सृज्य यजन्ते श्रद्धयान्विताः तेषां निष्ठा तु का कृष्ण सत्त्वमाहो रजस्तमः। श्रीभगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु। सत्त्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः
प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः अशास्त्रविहितं घोरं तप्यन्ते ये तपो जनाः दम्भाहंकारसंयुक्ताः कामरागबलान्विताः कर्षयन्तः शरीरस्थं भूतग्राममचेतसः मां चैवान्तः शरीरस्थं तान् विद्यासुरनिश्चयान् आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः रस्याः स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः कट्वं ललवणात्युष्णतीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेद्यं भोजनं तामसप्रियम् अफलाकाङ्क्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः अभिसन्धाय तु फलं दम्भार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तं यज्ञं विद्धि राजसम् विधिहीनमसृष्टान्नं मन्त्रहीनमदक्षिणं श्रद्धाविरहितं यज्ञं तामसं परिचक्षते देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते मनः प्रसादः सौम्यत्वं मौनमात्मविनिग्रहः भावसंशुद्धिरित्येतत् तपोमानसमुच्यते श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकाङ्क्षिभिर्युक्तैः सात्विकं परिचक्षते सत्कारमानपूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम् मूढग्राहेणात्मनो यत् पीडया क्रियते तपः परस्योत्सादनार्थं वा तत्तामसमुदाहृतम् दातव्यमिति यद्दानं
धीयतेनुपकारिणे देशे काले च पात्रे च तद्दानं सात्विकं स्मृतम् यत्तु प्रत्युपकारार्थं फलमुद्दिश्य वा पुनः दीयते च परिक्लिष्टं तद्दानं राजसंस्मृतम् अदेशकाले यद्दानम् अपात्रेभ्यश्च दीयते असत्कृतमवज्ञातं तत्तामसमुदाहृतम् ॐ तत्सदिति निर्देशो ब्रह्मणस्त्रिविधः स्मृतः ब्राह्मणास्तेन वेदाश्च यज्ञाश्च विहिताः पुराः तस्मादोमित्युदाहृत्य यज्ञदानतपः क्रियाः प्रवर्तन्ते विधानोक्ताः सततं ब्रह्मवादिनां तदित्यनभिसन्धाय फलं यज्ञतपः क्रियाः दानक्रियाश्च विविधाः क्रियन्ते मोक्षकाङ्क्षिभिः सद्भावे साधुभावे च सदित्येतत् प्रयुज्यते प्रशस्ते कर्मणि तथा सच्छब्दः पार्थ युज्यते यज्ञे तपसि दाने च स्थितिः सदिति चोच्यते कर्म चैव तदर्थीयं सदित्येवाभिधीयते अश्रद्धया हुतं दत्तं तपस्तप्तं कृतं च यत् असदित्युच्यते पार्थ न चातत्प्रेत्य नो इह ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे श्रद्धात्रयविभागयोगो नाम सप्तदशोऽध्यायः। हरिः ओं तत्सत् हरिः ओं तत्सत् हरिः ओं तत्सत्। एतस्य श्रद्धात्रय विभाग योग अध्यायस्य वयं किंचित भावम् अपि अवगच्छामः। यथा श्री भगवान् अर्जुनः वदति ये जनाः शास्त्रविधिम् उत्सृज्य श्रद्धया अन्विताः अन्यया विधया यजन्ते तेषां निष्ठा तु का कृष्ण सत्वम आहो रजस्तमः। अर्थात ये जनाः शास्त्र विधिं न मन्यन्ते ये किन्तु ते श्रद्धया अन्विताः सन्ति तेषु श्रद्धा अस्ति तर्हि शास्त्र विधिं त्यक्त्वा किन्तु श्रद्धापूर्वकं ये यजनं कुर्वन्ति तेषां निष्ठा का अस्ति सत्वनिष्ठा अस्ति रजोनिष्ठा अस्ति उत तमोनिष्ठा अस्ति। एतासु निष्ठात्रयेषु का निष्ठा अस्ति तर्हि श्री भगवानुवाच त्रिविधा भवति श्रद्धा देहिनां सा स्वभावजा सात्विकी राजसी चैव तामसी चेति ताम शृणु। श्री भगवान वदति यद देहिनां सा स्वभावजा श्रद्धा सात्विकी च
राजसी च तामसी इति। ये देहिनः सन्ति, ये देहं धरन्ति, तेषां स्वभावजा अर्थात स्वभावेन उत्पन्ना या निष्ठा अस्ति, तेषां श्रद्धा निष्ठा समानार्थौ द्वयोः। श्रद्धा सात्विकी अस्ति, राजसी अस्ति, तामसी अपि अस्ति। एवं त्रिविधा निष्ठा भवति। तां मत्तः शृणु, अहं तां निष्ठां वदामि। सा निष्ठा कीदृशी? सत्वानुरूपा सर्वस्य श्रद्धा भवति भारत। श्रद्धामयोऽयं पुरुषो यो यच्छ्रद्धः स एव सः। हे भारत, सर्वस्य श्रद्धा सत्व अनुरूपा भवति। सत्व अर्थात अंतःकरणम। यस्य यादृशम अंतःकरणम तस्य निष्ठा तादृशी एव भवति। अंतःकरणम अर्थात अंतःकरणम जायते भोजनेन जायते, जलेन जायते, संगेन जायते, व्यवहारेण जायते, पूर्व जन्मनः कृतानां कर्मणां द्वारा अपि जायते। अंतःकरणम यस्य यथा अंतःकरणम भवति तथा एव तस्य श्रद्धा भवति। तर्हि सर्वस्य श्रद्धा सत्व अनुरूपा, सत्व अर्थात अंतःकरण अनुरूपा भवति। अयं पुरुषः श्रद्धामयः अस्ति। अयं पुरुषः, पुरुषार्थात प्राणी, मनुष्यः इदानीम् अवगच्छामः वयं। श्रद्धामयः, अतः सः तथा एव भवति यथा तस्य श्रद्धा अस्ति। तस्य श्रद्धा अर्थात सः स्वयमेव। त्रिविधः जनाः भवन्ति। सात्विकाः जनाः देवान् यजन्ते। ये देवानां पूजनं कुर्वन्ति ते सात्विकाः भवन्ति। ये यक्ष रक्षसां पूजां कुर्वन्ति ते राजसाः भवन्ति। अन्ये ये भवन्ति तामसाः जनाः ते प्रेतान् भूतगणान् च यजन्ते। ते प्रेतान् भूतगणान् यजन्ते। प्रेतानां पूजनं कुर्वन्ति, भूतगणानां पूजनं कुर्वन्ति के तामसाः जनाः। किन्तु सात्विकाः जनाः तु देवान् एव यजन्ते। अशास्त्र विहितं घोरम तप्यन्ते ये तपो जनाः दम्बाहंकार संयुक्ताः कामराग बलान्विताः। अशास्त्र विहितं घोरम, ते जनाः अशास्त्र विहितं घोरम तपः तप्यन्ते। तत् तपः तप्यन्ते यत् तपः अशास्त्र विहितम् अस्ति, अर्थात शास्त्र विरुद्धम् अस्ति। शास्त्रम यस्य तपसः आज्ञां न ददाति तादृशं शास्त्र विहितं, शास्त्र आज्ञा याः विपरीतं ते घोरं तपः तप्यन्ते। तत्तपः कीदृशं भवति? दम्भाहंकार संयुक्ताः। दम्भेन अहंकारेण संयुक्ताः तत्तपः भवति। ते केवलम् अन्यान् प्रदर्शयितुं केवलम् अत्र तपः कुर्वन्ति, अन्येषाम् उपरि प्रभावं स्थापयितुम्। अहंकारयुक्तं कामरागबलान्विताः, तत्र कामः भवति, तेषां कामना भवति, रागः अस्ति, तत्र बलम् अस्ति, तत्र अहंकारः तेषाम् अस्ति, तत्सर्वं नाशयति। कर्षयन्तः शरीरस्थं, ते किं कुर्वन्ति? आत्मशरीरं, स्वकीयं शरीरं कर्षयन्तः। कर्षयन्तः अर्थात नाशं कुर्वन्तः, तस्मै कष्टं यच्छन्तः। भूतग्रामम् अचेतसः, तस्मै शरीरं भूतग्रामं च अन्तः शरीरस्थं माम् अपि। शरीरान्ते, शरीरस्य अन्तः कः अस्ति? परमात्मा अस्ति, आत्मा अस्ति। तर्हि तस्य शरीरस्य अन्तः अहम् अस्मि यद् यः, ते माम् ईश्वरं ते कर्षयन्तः, कष्टं यच्छन्तः, मह्यं ते दुर्बलं कुर्वन्ति, कृशं कुर्वन्ति।
तान अचेतसः आसुर निश्चयान विद्धि। तान अचेतसः ते अज्ञानिनः सन्ति, ते निश्चयेन एव असुराः सन्ति इति त्वं विद्धि, इति त्वं जानीहि। अग्रे चर्चा अस्ति आहार विषये। आहारस्त्वपि सर्वस्य त्रिविधो भवति प्रियः, यज्ञस्तपस्तथा दानं तेषां भेदमिमं शृणु। यथा यस्य अंतःकरणमस्ति तथैव तस्य आहारः प्रियः भवति। सात्विक जनस्य सात्विकः आहारः प्रियः, राजसी जनस्य राजसी आहारः प्रियः, तामस जनस्य तामस आहारः प्रियः। तर्हि तथैव आहारः अपि त्रिविधः भवति। यज्ञः तपः दानम् एतेषाम् अपि भेदत्रयम् एव भवति। अतः एतान् भेदान् त्वं मत्तः शृणु, अहं श्रावयामि। इदानीम् आहार विषये चर्चा अस्ति कि आयुः सत्त्वबलारोग्य सुखप्रीति विवर्धनाः, रस्याः स्निग्धाः स्थिरा हृद्या आहाराः सात्विकप्रियाः। एतादृशाः आहाराः सात्विकजनानां कृते प्रियाः भवन्ति। कीदृशाः? यैः आहारैः आयुः वर्धते, येन आहारेण सत्त्वं वर्धते, येन आहारेण बलं वर्धते, येन आहारेण आरोग्यं वर्धते, येन आहारेण सुखं वर्धते, येषु आहारेषु प्रीतिः भवति, प्रीतिविवर्धनाः ये सन्ति तादृशाः रस्याः अर्थात रसयुक्ताः, स्निग्धाः, स्निग्धा अर्थात तैलयुक्ताः, किंचित घृतम इत्यादिकं भवति तादृशाः, स्थिराः अर्थात शरीरे अधिक काल पर्यन्तं सत्वं दातुं ऊर्जां दातुं शरीरे सर्वविधम् आहारं दातुं ते आहाराः हृद्याः अपि भवन्ति। हृद्या अर्थात हृदये येषां विषये रुचिः अस्ति, हृदय अनुकूलाः, तादृशाः आहाराः सात्विकप्रियाः भवन्ति। एतादृशानाम् आहाराणां सेवनं यः सात्विकः जनः भवति सः करोति सर्वदा एव। तर्हि एतादृशाः आहाराः के? यथा आयुं वृद्धिं बलं च वर्धयितुम् आहाराः दुग्धं घृतं शाकं फलं शर्करा गोधूमः यवः चणकाः मुद्गः तण्डुलाः। एतादृशाः आहाराः सात्विकजनानां कृते प्रियाः भवन्ति। रस्याः अर्थात रसयुक्ताः पदार्थाः, यथा दुग्धमस्ति शर्करा अस्ति तादृशाः पदार्थाः रस्याः भवन्ति। स्निग्धार्थात एवं नवनीतं घृतम् इत्यादि सात्विक पदार्थाः, सात्विक तैलाः, सात्विकानि तैलानि। स्थिराः अर्थात येषां सेवनेन शरीरे ओजः वर्धेत, शरीरे बलं वर्धेत, तादृशाः स्थिराः। हृद्याः, हृद्याः इत्युक्ते मलिनानि न सन्ति आहाराः, ते ये आहाराः न मलिनाः अमलिनाः, ये अपवित्राः न सन्ति, तादृशाः आहाराः यान् दृष्ट्वा हृदय एव सात्विक रुचि जागृति, तादृशाः आहाराः हृद्याः इति कथ्यन्ते। तादृशाः आहाराः सात्विकप्रियाः। एतादृशाः आहाराः सात्विकजनाय प्रियाः भवन्ति। अग्रिमस्ति कट्वं ललवणात्युष्ण तीक्ष्णरूक्षविदाहिनः आहारा राजसस्येष्टा दुःखशोकामयप्रदाः। कटु, अम्ल, लवण, अति उष्ण, तीक्ष्ण, रूक्ष, विदाहिनः, दुःख शोक आमयप्रदाः। एते आहाराः राजसस्य इष्टाः भवन्ति। यथा ये आहाराः
कटवः सन्ति, कटु आहारः यः अस्ति अम्लयुक्तः आहारः अधिक अम्लयुक्तः, यथा कटु इति यथा निम्बः कार्वेल्लं तादृशाः पदार्थाः कटु अत्र उच्यन्ते। कटु इति केचन मरीचिकां प्रति वदन्ति, किन्तु अत्र तीक्ष्णपदमस्ति, तीक्ष्णता मरीचिकायाः कृते एव उक्तमस्ति। अतः कटु इति कड़वा, आम्लम् इति खट्टा, लवणयुक्तं, लवणयुक्तम् इति यत्र अधिकं लावणिकं भवेत्, अधिक नमकीन, अति उष्ण, केचन जनाः साक्षात् तादृशीं रोटिकां खादन्ति यथा उष्णाति उष्णम्। एवमेव केचन बहु शीतलं खादन्ति, शीतलं नाम यथा पयोहिमं भवति, तथा चिल्ड, तथैव जलं पिबन्ति। तीक्ष्ण अर्थात अत्र एतस्य तात्पर्यः तीक्ष्णम् अर्थात मरीचिकायुक्तम्। रूक्ष, रूक्षाणि अन्नानि, यानि अन्नानि रूक्षाणि, रूखे, रूखापन, भाड़ में भूंजे, तादृशाः आहाराः। विदाहिनः, ये दाहकारकाः भवन्ति एतादृशाः आहाराः। एतादृशाः आहाराः दुःखं यच्छन्ति, शोकं यच्छन्ति, आमयप्रदाः, आमय अर्थात रोगप्रदाः। ते एते आहाराः दुःखं शोकं रोगं च यच्छन्ति। एतेषां भोजनेन जिह्वायां तालौ च ज्वलनं भवति, दन्तेषु पीडा भवति। बहु उष्णं खादामः, पुनः बहु शीतलं खादामः। उष्णशीतलखादनेन सर्वमेव नष्टं भवति, दन्तेषु अत्यन्तं पीडा भवति, चर्वणे अपि बहु समस्या आयाति, नेत्रयोः नासिकायां च जलम् आगच्छति, हिक्का आगच्छति, बारंबारं कासः आगच्छति, कष्टं भवति अत्यन्तं, मुखात् शीष्कार इति ध्वनिः निस्सरति, अनन्तरं खादित्वा पश्चात्तापः भवति, तस्य नाम शोकः। अनन्तरं तेषां भक्षणात् परं, तेषां खादनात् परं ये रोगाः जायन्ते, ते रोगाः अर्थात् आमयः। एतादृशाः कटु आहाराः, अम्लाहाराः, लवणाहाराः, अत्युष्णाहाराः, तीक्ष्णाहाराः, रूक्ष आहाराः, दाहकारकाः ये आहाराः सन्ति, ते शोक दुःख आमयप्रदाः सन्ति। एतादृशाः आहाराः राजसस्य पुरुषस्य इष्टाः। राजसी पुरुषाय एते आहाराः इष्टाः सन्ति। अग्रिमः श्लोकः। यातयामं गतरसं पूतिपर्युषितं च यत् उच्छिष्टमपि चामेध्यं भोजनं तामसप्रियम्। यातयामम् अर्थात, यामम् अर्थात एक प्रहर भवति। दिनस्य चत्वारः भागाः, एकः भागः अर्थात एक प्रहर। रात्रि भवति, रात्रेः अपि चत्वारः भागाः, तत्रापि एकम् एकं प्रहरं कृत्वा चत्वारः रात्रिकालीन प्रहराः, चत्वारः दिवसकालीन प्रहराः। अतः अष्ट प्रहराः, अष्टयाम, आठों याम। एवं अष्ट यः यातयामम् अस्ति अर्थात एक प्रहर पूर्वम एव यद अस्ति, एक प्रहर पहले का अर्थात घंटात्रय पूर्वम यद भोजनम निर्मितम अस्ति तद भोजनम भोक्तुम योग्यम न भवति। कारणं तस्य रसः निर्गच्छति, तस्य पौष्टिकता समाप्ता भवति। एतेन कारणेन तद भोजनं सात्विकाय भोक्तुं निषिद्धम् अस्ति, तद भोजनं तामसप्रियम् अस्ति।
अत्र यातयामस्य अर्थः कृतः अस्ति अर्धपक्वम अपक्वम किंचित, अपक्वम अन्नम अथवा अपक्वम फलम भवेत् तादृशम यद अस्ति तद अस्ति तामसप्रियम। अर्थात यद भोजनम अर्धपक्वम अस्ति अपक्वम अस्ति तादृशम भोजनम तामसप्रियम अस्ति। गतरसम यस्य भोजनस्य फलस्य वा रसम गतम भवेत्, रसम नष्टम जातम रसम समाप्तम जातम तद अस्ति तामसप्रियम। यथा कतिचन फलानि भवन्ति तेषां रसः शुष्कः भवति, यथा नारंगम भवति, इक्षु भवति, तादृशं गतरसम। पूति, पूति इति दुर्गंधयुक्तम। पूति अत्यंतम महत्वपूर्णम अस्ति। पूति अर्थात येषु खाद्य पदार्थेषु वा पेय पदार्थेषु दुर्गंधः आयाति ते पदार्थाः पूति इति उच्यन्ते। दुर्गंध आयाति सामान्य भोजने वयं पश्यामः पलाण्डुः अस्ति, प्याज, लशुनम् अस्ति, लहसुन, लशुनं पलाण्डुयोः अत्यन्तं दुर्गन्धः आयाति। लशुन खादनेन आलस्यम अपि वर्धते, निद्रा अपि अधिका आगच्छति, शरीरात् यत् स्वेदकम निस्सरति, शरीर से जो पसीना निकलता है उसमें भी बदबू आती है लहसुन प्याज की। इसलिए लशुनम पलाण्डु इति पूतियुक्तम अस्ति। अथवा तादृशाः पदार्थाः येषु दुर्गंधः उत्पादिता भवेत्। कुछ पदार्थ ऐसे भी होते हैं जिनमें दुर्गंध पैदा की जाती है, ऐसे पदार्थ तामसजनाय प्रियाः भवन्ति। पर्युषितम च, पर्युषितम माने परिउषितम, एक दिन पूर्वम निर्मितम भोजनम अर्थात बासा अन्न। पर्युषितम रात्रि अतीता अस्ति तदा भोजनं निर्मितम् आसीत्, तद् भोजनं बासी भवति, तद् खादनेन विभिन्न प्रकारेण रोगाः जायन्ते। अथवा तादृशानि फलानि अपि सन्ति ये बहुपूर्वं वृक्षेभ्यः त्रोटिताः, येषां रसः गतः, तानि फलानि अपि पर्युषितानि इति उच्यन्ते। च यत् इतोपि उच्छिष्टम, उच्छिष्टम अर्थात झूठा। अस्माकं भोजनात् परम यद अवशिष्टम भवति, किसी के खाने के बाद जो बचता है वह होता है उच्छिष्टम। उच्छिष्टम अपि च अमेध्यम, और अमेध्यम अपि। अमेध्यम अर्थात मांस, अंडा, हिंसामय इत्यादिकम, शराब, ताड़ी, जो वस्तुएं स्वभाव से अपवित्र हैं, जो संग दोष से अपवित्र हो गई हैं, वस्तु से अथवा स्थान से या पात्र से या किसी व्यक्ति के संयोग से या अन्याय या अधर्म से उपार्जित असत धन के द्वारा प्राप्त वस्तुएं जो होती हैं उनमें अपवित्रता आ जाती है, उन वस्तुओं को अमेध्य कहते हैं। तो मांस, सभी प्रकार के अंडे, शराब और इनके साथ में ही गांजा, भांग, अफीम, तंबाकू, सिगरेट, बीड़ी, अर्क, आसब भी आते हैं दवाइयों में, अपवित्र दवाइयाँ इत्यादि एतादृश पदार्थाः तमोगुण पदार्थाः सन्ति। ये सब तमोगुणी हैं और सभी ये तामसी हैं। एतादृशानि भोजनानि तामस प्रियानि, तामस जनाय प्रियम भोजनम एतादृशम भवति। यत् भोजनम यातयामम, यत् भोजनम गतरसम, पूति अर्थात दुर्गंधयुक्त, पर्युषितम अर्थात बासा, उच्छिष्टम अर्थात झूठा, और अमेध्यम अर्थात मांसाहार जैसा भी कह सकते हैं हम इसको, अथवा
नशेले जो पदार्थ होते हैं, नशीले, वे सब होते हैं जिनसे तामसी वृत्ति आती है, वो सब तामस व्यक्ति को प्रिय होते हैं। एतादृशानि भोजनानि तामसाय प्रियाणि भवन्ति। अफलाकांक्षिभिर्यज्ञो विधिदृष्टो य युज्यते यष्टव्यमेवेति मनः समाधाय स सात्विकः। इदानीं पर्यन्तम् आहाराणां विषये चर्चा आसीत्। इतः परम् अग्रे यज्ञानां भेदाः सन्ति। यज्ञाः अफलाकांक्षिभिः यज्ञः। यज्ञः कीदृशः भवेत्? अफलाकांक्षिभिः। भाई यज्ञस्य, दानस्य, तपसः एतेषां त्रिभेदाः। तर्हि अत्र यज्ञविषये उच्यते अफलाकांक्षिभिः यज्ञः विधिदृष्टः यः युज्यते। यह विधिदृष्टः अर्थात वेद शास्त्रों पुराणों के अनुसार यस्य उपदेशः कृतः अस्ति, जिसका उपदेश किया है वर्ण आश्रम धर्म के अनुसार कि इस प्रकार से करना आपको विहित है, निर्दिष्ट है। तादृशम यज्ञः यष्टव्यम, वैसा यज्ञ उस यज्ञ को करना ही चाहिए। कर्तुम योग मया यष्टव्यम, ये मुझे यज्ञ करना है, ऐसा मन के शास्त्रों ने उपदेश किया है, इसलिए मुझे इसको यज्ञ को करना चाहिए। मैं अवश्य ही उस यज्ञ को करूं, और यज्ञ को करने के बाद में मुझे किसी प्रकार की फल की इच्छा नहीं है, केवल शास्त्रों ने कहा है इसलिए मैं यज्ञ को कर रहा हूं। ऐसा सोचकर जो यज्ञ को करता है, इति विधाय यह यज्ञम करोति सह सात्विकः भवति इति मनः समाधाय। ऐसा मन में समाधान करके पुनः अफलाकांक्षी भी, माने बिना फल की इच्छा के, केवलम देवानाम प्रीत्यर्थम, केवलम ईश्वरस्य प्रीत्यर्थम, ईश्वर की प्रीति के लिए जो बिना फल की आकांक्षा के यज्ञ किया जाता है, सह यज्ञः सात्विकः इति मन्यते। अग्रे अभिसंधाय तु फलम दंभार्थमपि चैव यत् युज्यते भरतश्रेष्ठ तम यज्ञम विद्धि राजसम। अभिसंधाय अर्थात लक्ष्यम कृत्वा, अभिसंधाय तु फलम दंभार्थम अपि च, अब मतलब ऐसे दंभाचरणाय, दंभ अर्थात वयम जानीमान, दंभ माने होता है दूसरों को दिखाना, केवल अंदर मन में कुछ और बात है, दूसरों के लिए थोड़ी दिखाने के लिए, कुछ फल के उद्देश्य से। फलम अपि अभिसंधाय, यत् यज्यते, जो यज्ञ किया जाता है, फल कई प्रकार के हो सकते हैं, स्त्री, पुत्र, धन, ग्रह माने मकान, मान, बड़ाई, प्रतिष्ठा, विजय आदि। कुछ नहीं तो अच्छे लोगों की प्राप्ति होगी, स्वर्गलोक की प्राप्ति होगी, सुख प्राप्त हो जाए मुझे, ऐसे फलों को उद्देश्य में रखकर यह यज्ञ क्रियते सह यज्ञ राजसम विद्धि, उस यज्ञ को राजस जानो। अग्रिमास्ति विधिहीनमसृष्टान्नम मंत्रहीनमदक्षिणम श्रद्धा विरहितम यज्ञम तामसम परिचक्षते। अब ये तृतीय प्रकारकम यज्ञम आगतम अस्ति कि विधिहीनम, विधिहीनम अर्थात शास्त्र विधिना हीनम यद यज्ञम अस्ति, शास्त्र विधि से हीन, असृष्टान्नम, जिसमें अन्न का दान नहीं किया है वह, मंत्रहीनम यद यज्ञम मंत्रेण हीनम अस्ति, बिना मंत्र के वैसे ही आग में स्वाहा कर रहे हैं, अदक्षिणम, जिसके लिए उचित
ब्राह्मण समुदाय को, यज्ञ कराने वालों को उनकी योग्यता के अनुसार दक्षिणा ना दी गई हो। दक्षिणा दी है लेकिन कम दी है, वो भी नहीं चलेगी। इसलिए विधिहीनम असृष्टान्नम मंत्रहीनम अदक्षिणम इतोपि श्रद्धा विरहितम अस्माकं मनसि श्रद्धा एव नास्ति। बस बैठे हैं, केवल दूसरों को दिखाने के लिए ढोंग कर रहे हैं, पाखंड कर रहे हैं। तादृशम यज्ञम तामसम परिच विधिहीनम असृष्टान्नम अन्नदान से रहित, मंत्रहीनम मंत्रों से हीन, अदक्षिणम बिना दक्षिणा के, श्रद्धा विरहितम बिना श्रद्धा के, यदि यज्ञम क्रियते तत्तामसम परिचक्षते। देवद्विज गुरु प्राज्ञ पूजनम शौचमार्जवम ब्रह्मचर्यमहिंसा च शारीरंतप उच्यते। देव द्विज गुरु प्राज्ञ पूजनम। अब अग्रे इदानीं पर्यन्तं त्रिविधानि यज्ञानि आसन्। इदानीं देव द्विज, यहाँ तप है। अब ये त्रिविधानि तपांसी, देव द्विज, देवानां पूजनम अर्थात यम देवम अहम मन्ये यथा ब्रह्मा शिव सूर्यः चंद्रः दुर्गा अग्निः वरुणः यमः इंद्रः इत्यादयः ये शास्त्रोक्त देवताः सन्ति, देवाः सन्ति, ते सर्वेपि तेषु सर्वेषाम् अथवा कस्यचित् एकस्य देवस्य पूजा क्रियते। द्विज, द्विज अर्थात ब्राह्मण क्षत्रिय वैश्य, किंतु अत्र क्षत्रिय वैश्य इति न गृह्यते। अत्र केवलं द्विज रूपेण अत्र ब्राह्मणः एव गृह्यते। यः ब्राह्मणः अस्ति सः एव, तस्य ब्राह्मणस्य पूजनं। गुरु, गुरु इति अस्माकं गुरवः भवन्ति, येभ्यः वयं शिक्षां गृहीतवन्तः गृह्णीमः वा, ये अस्माकं ज्येष्ठाः सन्ति, पिता माता पितामहः अन्ये, ये अस्माकम् अपेक्षया आयुषि अपि ज्येष्ठाः सन्ति, उत ज्ञाने ज्येष्ठाः सन्ति, श्रेष्ठाः सन्ति, उत आचरणे ज्येष्ठाः श्रेष्ठाः सन्ति, ते सर्वेपि गुरुरूपेण एव मन्यन्ते। तादृशाः जनाः गुरवः एव। अतः प्राज्ञ पूजनम, प्राज्ञ अर्थात ये विद्वांसाः सन्ति, ये ईश्वरं यजन्ते, ये महात्मनः सन्ति, तेषां सर्वेषां पूजनम अर्थात तान् वयं यथा योग्यम आदरं सत्कारं कुर्मः, नमस्कारं कुर्मः, दंडवत् प्रणामान् कुर्मः, तेषां चरण प्रक्षालनं कुर्मः, पाद प्रक्षालनं कुर्मः, तेषां कृते यथावसरं चंदनं पुष्पं धूपं दीपं नैवेद्यम इत्यादिकं समर्पयामः, दक्षिणाम् अपि समर्पयामः। तादृशं पूजनम् अर्थात येन कर्मणा तेषां कृते सुखं भवतु तादृशं पूजनं करणीयम्। केषां? देवानां द्विजानां गुरूणां प्राज्ञानाम् एतेषां पूजनं करणीयम्। इतोपि शौचम आर्जवम, शौचम अर्थात शुचिता। शुचिता कीदृशी? शारीरिक शुचिता अत्र उक्ता अस्ति। शरीरं पवित्रं भवेत्, शरीरं स्नानेन एव शुद्धं भवति। यदि स्नानं न कुर्मः, वयं केवलम् एवं हस्तं मुखं प्रक्षालयामः, केवलं अनन्तरं किमपि गन्धम् अर्थात सुगन्धिद्रव्यं वयं लेपयामः, एवं कार्यं न चलति। प्रतिदिनं शरीरं स्नातव्यं, शरीरेण स्नातव्यमेव प्रतिदिनम्। अतः स्नानेन शुद्धजलेन मृत्तिकया फेनकेन वा कथञ्चिदपि स्नानं भवतु एव। अतः स्नानं परमम् आवश्यकं।
स्नानेन एव शौचम भवति। आर्जवम, अत्र आर्जवम अर्थात ऋजुतायाः अभावः, टेढ़ेपन का अभाव। शरीर में कोई टेढ़ापन नहीं होना चाहिए। टेढ़ापन अर्थात ऐंठ। केचन चलंती, बहु एवं अकड़ के चलते हैं कुछ लोग, जबरन में ही हाथ पांव फैलाते रहते हैं, अपने आप को देखते रहते हैं दिखाने के लिए। तो तादृशम न करणीयम। शरीर में भी और मन में भी ऋजु आर्जवम हो, मतलब सरलता हो, सहजता हो। और ब्रह्मचर्यम, ब्रह्मचर्यम वयम जानीमः। ब्रह्मचर्यम अर्थात शरीर संबंधी सर्व प्रकारेण मैथुनस्य त्यागः। किसी भी प्रकार स्त्री पुरुष संयोगः एतस्य त्यागः इति ब्रह्मचर्यम उच्यते। ब्रह्मणि चरति यः सः ब्रह्मचारी। अहिंसा, अहिंसा अर्थात न हिंसा। हिंसा अर्थात मनसा वाचा कर्मणा क्रियया वा कमचित् अपि वयं कष्टं दद्मः इति हिंसा अस्ति। किंतु मनसा वाचा कर्मणा कमपि वयं कष्टं न दद्मः तद अहिंसा। तो एतानि सर्वाणि शारीरिक तपांसि, शारीरिकानि तपांसि उच्यन्ते। देवताओं का, ब्राह्मणों का, गुरुओं का, विद्वानों का, महात्माओं का पूजन, शरीर की शुद्धि, शरीर की सरलता, ब्रह्मचर्य का पालन, अहिंसा चा, ये शारीरिक तप कहे गए हैं। सप्तदशाध्यायस्य 15 श्लोकः। अनुद्वेगकरं वाक्यं सत्यं प्रियहितं च यत् स्वाध्यायाभ्यसनं चैव वाङ्मयं तप उच्यते। पूर्वम् आसीत् शारीरिकं तपः, इदानीमस्ति मानसिकं तपः। भाई, तो मानसिकं तपः अर्थात अनुद्वेग वाङ्मयं तपः अनुद्वेगकरं वाक्यम। अस्माकं मुखात् कस्मैचिदपि उद्वेगं दातुं वाक्यं न निस्सरेत्। सर्वदा अस्माकं वाणी संतुलिता भवेत्, प्रिया भवेत्, वाणी सत्या भवेत्। यां वाचं श्रुत्वा जनाः उद्वेलिताः न भवेयुः तादृशं वाक्यं वक्तव्यम्। सत्यं वक्तव्यं। सत्यस्य परिभाषां वयं जानीमः। सत्यं ब्रूयात् प्रियं ब्रूयात्, न ब्रूयात् सत्यमप्रियं। प्रियं च नानृतं ब्रूयात्, एष धर्मः सनातनः। सनातनः धर्मः अस्ति सत्यं भवेत् किन्तु प्रियम् अपि भवेत्, हितं भवेत् किन्तु सत्यम् अपि भवेत्, मिथ्या भाषणं न भवेत्। तो वाणी द्वारा तपः अर्थात अनुद्वेगकरं वाक्यम, सत्यं वाक्यम, प्रियं वाक्यम, हितं वाक्यम, एतादृशानि वाक्यानि मुखेन वक्तव्यानि। यद यादृशं श्रुतं, यादृशं अनुभूतं, तादृशम एव वक्तव्यम। जैसा सुना है, जैसा देखा है, जैसा समझा है, वैसा का वैसा बताना, उसमें कोई लाग लपेट कुछ जोड़ना करना नहीं। इसको बोलते हैं सत्य बोलना और प्रिय बोलना और हितकारी बोलना। स्वाध्यायाभ्यसनम, स्वाध्याय में अभ्यस्त, जो स्वाध्याय से अभ्यस्त है अर्थात प्रतिदिनम स्वाध्यायः करणीयः। स्वाध्याय प्रवचनाभ्याम मा प्रमदितव्यम, उपनिषद वाक्यम अस्ति। तो स्वाध्याय करें अर्थात वेदों का, शास्त्रों का, पुराणों का, जो हमारे भारतीय संस्कृति के ग्रंथ हैं उनका अध्ययन नियमित है प्रतिदिन। जिस प्रकार
भोजन करना नियमित है, स्नान करना नियमित है, ब्रश करना आवश्यक है, जिस प्रकार से हमारे दैनिक क्रिया के जो भी कार्य हैं वो आवश्यक है, उसी प्रकार से स्वाध्याय का अभ्यास भी आवश्यक है। बिना स्वाध्याय के कभी कोई नहीं बढ़ा। स्वाध्याय स्वयं का अध्याय भी, स्वयं का अध्ययन भी, और वेद शास्त्रों का अध्ययन भी, ये सब करना चाहिए। उसको बोलते हैं स्वाध्यायाभ्यसनम, अर्थात स्वाध्याय के अभ्यास में लगा हुआ व्यक्ति होना चाहिए। इसमें सभी प्रकार के वेद, वेदांग, स्मृति, पुराणानि, स्तोत्रादीनां पठनम पाठनम, भगवतः गुणानां प्रभावः, नाम उच्चारणम एवं भगवतः स्तुति इत्यादिकं सर्वं स्वाध्यायाभ्यसनम इति उच्यते। इति वाङ्मयं तप उच्यते। एतादृशानि सर्वाणि कार्याणि वाङ्मय तपांसि उच्यन्ते। वाङ्मय के तप कहे जाते हैं। वाणी के तप, वाणी की तपस्या है ये। शारीरिकम तपम और वाचिकम तपम, वाङ्मय तपम। अग्रे मानसिकम तप। तप जो है वो 3 प्रकार के हैं। शारीरिक तप हैं, वाचिक तप हैं और मानसिक तप है। शारीरिक की बात कर चुके, वाचिक माने वाणी संबंधी तपों की बात कर चुके। अब यह मानसिक तपों की बात है। मनः प्रसादः सौम्यत्वं मौनमात्म विनिग्रहः भाव संशुद्धिरित्येतत् तपो मानसम उच्यते। मनः प्रसादः अर्थात मनसः प्रसन्नता, मन की प्रसन्नता। मनः प्रसादः अर्थात मनसि विषादः, भयं, चिंता, शोकः, व्याकुलता, उद्विग्नता इत्यादीनां दोषानां अभावः भवतु। मनसि प्रसन्नता भवेत, हर्षः भवेत, और बोध शक्ति से युक्त माने मन हमारा सब कुछ चेतना में रहे, ज्ञान में रहे, ऐसा मन प्रसन्न हो। कभी कभी होता है हम लोगों का मन प्रसन्न, तो उसको अनुभव करें। अनंतरम सौम्यत्वम। सौम्यत्वम किम भवति भाई? सौम्यता, कोमलता, सर्वैः सह व्यवहारे मधुरता, व्यवहार में मधुरता हो सर्वदा। मन में भी, शरीर में, वाणी में तो हो, ऊपर हो चुका है ये, किंतु यह मन की बात है कि मन में होगी तो ही शरीर में और वाणी में आएगी, नहीं तो नहीं आ पाएगी। तो जैसे रूखापन होता है, डाह होती है, ईर्ष्या, कभी हिंसा प्रतिहिंसा की भावना आती है, क्रूरता की भावना, निर्दयता और ताप आदि जो दोष हैं वो सब खत्म कर दिए हों, निकल गए हों मन से। जब वो निकल जाएंगे तदा मनः स्वयमेव शांतम भविष्यति, शीतलम भविष्यति, तस्य नाम एव सौम्यत्वम अस्ति। मन से सौम्यता। मौनम। मौनम इति किम? मौनम अर्थात अनर्गल वार्ता ना करनीया, कोई भी ऐसी बात फालतू की नहीं करना, और जो काम की बात है वही करना, और सर्वदा आत्मचिंतन में भगवतः गुणेषु, भगवतः प्रभावेषु, तत्वज्ञाने, भगवतः स्वरूपे, भगवतः लीलासु, भगवतः नामस्मरणे एव अस्माकं विचारः भवतु। अन्य बाह्य विषयेषु मौनम एव भवतु। बाहरी विषयों में मौन हो, जबकि होता यही है, उल्टा होता है इसके कि बाहरी विषयों की हमेशा बात करेंगे और भगवान की या ऐसी अच्छी अच्छी बातें कहीं नहीं करेंगे। आत्मविनिग्रह अर्थात अंतःकरणस्य चंचलतायाः सर्वथा नाशः भवति, और उसको स्थिर कर लेना। अंतःकरण आत्मा स्थैर्यम, यदा चंचलतायाः नाशः भवति तदा एव आत्मनि निग्रहः भवति। निग्रह अर्थात नियंत्रणम, कंट्रोल। एवं आत्म विनिग्रह भवेत। भाव संशुद्धि ही, भाव संशुद्धि इति अंतःकरणे
रागः द्वेषः कामः क्रोधः मद मत्सर ईर्ष्या वैर घृणा तिरस्कार असूया असहिष्णुता प्रमादः व्यर्थ विचाराः इष्टानां विरोधा अनिष्टानां चिंतनम एवं दुर्भावानां या स्थिति अस्ति मनसि सा सम्यक नास्ति तेषां स्मरणम न भवतु, वैसा मन ना हो, किसी प्रकार का अनिश्चिंतन ना हो मन में। ऐसे दुर्भावों का नष्ट हो जाना और इनके जो विरोधी भाव हैं यथा दया क्षमा प्रेम विनय इत्यादि सद्भावानां विकासः एवं भाव संशुद्धि अस्ति। एतत् मानसम तपः उच्यते, यह सब जो है वो मानसिक तप कहा जाता है। अद्यतनः अंतिमः श्लोकः। श्रद्धया परया तप्तं तपस्तत्त्रिविधं नरैः अफलाकांक्षिभिर्युक्तैः सात्विकं परिचक्षते। अब तप मानसिक वाचिक शारीरिक तपांसी यौवन, ये तप तीन प्रकार से बताए। शारीरिक और वाचिक माने वाणी के तप और मन के तप, ये तप हैं तीन प्रकार के। इनमें सात्विकता भी बताई है, राजसिकता भी है, मानसिक भी है। अब वो कौन सा कैसा होता है तो ये देखेंगे कि श्रद्धया परया तप्तम, परा श्रद्धया परम श्रद्धा से, परम श्रद्धया यत कृतम अस्ति, यत तप्तम तपः अस्ति, जो परम श्रद्धा से तपा हुआ तप है, तत त्रिविधम, वह भी तीन प्रकार से होता है। नरई है त्रिविधम क्रियते, के कई है अफलाकांक्षी भी, फलस्य इच्छाम बिना आकांक्षाम बिना च यत् तपः क्रियते तत्तपः सात्विकम परिचक्षते, अर्थात उच्यते उद्यते इति कथ्यते इति भावः युक्तये। तो अफलाकांक्षी भी, ये फलस्य इच्छाम न कुर्वन्ति किंतु मम कार्यमस्ति अतः अहम परम श्रद्धया तद तादृशम उपर्युक्तम त्रिविधम तपः, मानसिक तपः, वाचिक तपः, वाङ्मयं तपः तथा च शारीरिकं तपः अहम करिष्यामि, मया करणीयमेव अस्ति, एतादृशानि कार्याणि मया करणीयानि एव, तानि कार्याणि एव यः करोति सः एव सात्विकः उच्यते। तादृशं तपः एव सात्विकं तपः कथ्यते इत्येवं भावः। इतोपि एकं शक्यते वक्तुं। सत्कारमान पूजार्थं तपोदम्भेन चैव यत् क्रियते तदिह प्रोक्तं राजसं चलमध्रुवम्। सत्काराय मानाय पूजार्थम तपः दम्भेन च एव यत् क्रियते तत् एह प्रोक्तम राजसम चलम अध्रुवम भवति। एतावत् पठित्वा विरमामः, समयः सञ्जातः अस्ति। अष्टादशाध्यायस्य अन्तिमं श्लोकं वयं निष्कास्य पठामः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नीतिर्मतिर्मम। हरिः ओम तत्सत्, हरिः ओम तत्सत्, हरिः ओम तत्सत्। जय श्री कृष्ण। श्वः पुनः नववादने मिलामः। तावत् जय श्री कृष्ण। पुनरेकवारं संस्कृत दिनस्य
सर्वेषां कृते बहव्यः शुभकामनाः।